श्री नरसिंह मन्त्रराजपदस्तोत्रम् वृत्तोत्फुल्लविशालाक्षम् विपक्षक्षयदीक्षितम् निनादत्रस्तविश्वाण्डम् विष्णुमुग्रं नमाम्यहम् सर्वैरवध्यतां प्राप्तं सफलौघन्दिते सुतं नखाग्रे शकलीचक्रे यस्तं वीरं नमाम्यहम् पादावष्टब्धपातालम् मूर्धाविष्टत्रिविष्टपम् भुजप्रविष्टाष्टदिशम् महाविष्णुं नमाम्यहम् ज्योतिषर्केन्दुनक्षत्रज्वलनादीन् न्यनुक्रमात् ज्वलन्ति तेजसायस्य तञ्ज्वलन्तं नमाम्यहम् सर्वेन्द्रियैरपि विना सर्वं सर्वत्र सर्वदा जानाति यो नमाम्याद्यं तमहं सर्वतोमुखम् नरवत्सिंहवच्चैव रूपं यस्य महात्मनः महासटं महादंष्ट्रम् तन्नृसिंहं नमाम्यहम् यन्नामस्मरणात् भीताः भूतवेताळ राक्षसाः रोगाद्याश्च प्रणश्यन्ति भीषणन्तम् नमाम्यहम् सर्वोपियं समाश्रित्य सकलं भद्रमश्नुते श्रिया च भद्रया जुष्टो यस्तं भद्रं नमाम्यहम् साक्षात् स्वकाले सम्प्राप्तं मृत्युं शत्रुगणानपि भक्तानां नाशयेद्यस्तु मृत्युमृत्युं नमाम्यहम् नमस्कारात्मकं यस्मै विधायात्मनिवेदनम् नमस्कारात्मकं यस्मै विधायात्मनिवेदनम् त्यक्तदुःखोऽखिलान् कामानश्नुते तं नमाम्यहम् त्यक्तदुःखोऽखिलान् कामानश्नुते तं नमाम्यहम् दासभूताः स्वतः सर्वे ह्यात्मानः परमात्मनः अतोऽहमपि ते दास इति मत्वा नमाम्यहम् शङ्करेणादरात् प्रोक्तं
पदानां तत्व मुत्तमं त्रिसंध्याय पठे तस्य श्रीर विद्यायुष्च वर्धते त्रिसंध्याय पठे तस्य श्रीर विद्यायुध वर्धते श्रीर विद्यायुष्च वर्धते इति श्री नरसिंह मंत्रराजपदस्तोत्रम् संपूर्णम्।